इयम् आकाशवाणी सम्प्रति वार्ताः प्रवाचिका सुषमा कुमारी आदौ मुख्य वार्ताः अनावश्यक पुराण न्यायालयेषु प्रकरणानां संख्यां न्यूनीकर्तुं साहाय्यं कृतवन्तः तथा च एतादृशः विधयः निरसिताः इति प्रधानमन्त्री नरेन्द्र मोदी अवदत्। प्रधानमन्त्रिणा एम्स गुवाहाटी तथा असमदेशे अनेकाः विकास परियोजनानाम् उद्घाटनं कृतम्। कथयति यत् विगत नववर्षेषु पूर्वोत्तरे सामाजिक मूल संरचनायाः प्रमुखः प्रवर्धनः अभवत्। वित्तमन्त्री कथयति यत् क्रिप्टो सम्पत्त्याः कृते वैश्विक नीति प्रतिक्रियाः आवश्यकाः। विदेशमन्त्री डॉ एस जयशंकर मोजाम्बिके बूजी सेतोः उद्घाटनं करोति। भारतं जापानं फ्रांस च श्रीलंका ऋणदातृणां कृते साधारण मञ्चस्य घोषणां कृतवन्ति। अपि च विशु रोंगाली बिहु नववर्ष वैशाखादि मेषादि पुठड्डु पर्व देशस्य विभिन्नेषु भागेषु पिरप्पु उत्सवः आचर्यते। अथ वार्ताः विस्तरेण प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य असमराज्ये चांगसारी जनपदे समारोहे एकस्मिन् एम्स इति अखिल भारतीय आयुर्विज्ञान संस्थानं गुवाहाट्याय समर्पितमस्ति। श्रीमोदिना नलबाजी नौगांव कोकराझार जनपदे त्रयः मेडिकल महाविद्यालयाः अपि समुद्घाटिताः। अवसरे अस्मिन् जनान् सम्बोधयन् प्रधानमन्त्रिणोक्तं यत् पूर्वोत्तर राज्यानां कृते इदं प्रथमं एम्स संस्थानं वर्तते येन स्वास्थ्य उपचार संरचना सुदृढी भविता। गत नववर्षावधौ पूर्वोत्तर सम्पर्क सुविधाः परिष्कृताः। तेन भणितं यत् स्वास्थ्य शिक्षा क्षेत्रं समेत्य सामाजिक आधारभूत संरचना क्षेत्रम् अपि प्रगतिपथे अग्रे सरति। समारोहे अस्मिन् प्रधानमन्त्रिणा आईआईटी इति गुवाहाट्याम् असम एडवांस हेल्थ केयर इनोवेशन इंस्टीट्यूट इत्यस्यापि आधारशिला संस्थापितास्ति। श्रीमोदिना असमराज्ये कोट्योत्तर दशलक्षाधिकाः लाभार्थिनां कृते आयुष्मान भारत प्रधानमन्त्री जनौषधि योजना पत्राणि अपि वितरितानि। वित्तमन्त्री निर्मला सीतारमण इत्यनेनोक्तं यत् वैश्विक रूपेण क्रिप्टो सम्पत्त्याः विषये नीति निर्णयाः करणीयाः यत् एतेन उदयमानाः विकसिताः च अर्थव्यवस्थाः प्रभाविताः भवितुम् अर्हन्ति। भारतस्य G20 राष्ट्रपतित्वस्य अधीनं G20 वित्तमन्त्रिणां केन्द्रीय बैंकस्य गवर्नर इत्यस्य च द्वितीय सभायाः समापन समये वाशिंगटन नगरे मीडिया संचार माध्यमेभ्यः ज्ञापयन् सः एतत् अवदत् यत् अन्ताराष्ट्रिय मुद्राकोषस्य विश्व बैंक समूहस्य च वसन्त समागमस्य पार्श्वे अस्य मासस्य दिनांकेषु एषा सभा अभवत्। समागतस्य अपेक्षित परिणामस्य विषये श्रीमती सीतारमण इत्यनेन सूचितं यत् वित्तमन्त्रिणः केन्द्रीय बैंकस्य राज्यपालाः च न्यून मध्यम आय देशेषु वर्धमानं ऋणभारं स्वीकृतवन्तः। तस्य निवारणाय बहुपक्षीय समन्वयस्य सुदृढीकरणस्य आवश्यकतायां च बलं दत्तवन्तः। वैश्विक अर्थव्यवस्था अन्ताराष्ट्रिय वित्तीय व्यवस्था स्थायी वित्तस्य वित्तीय क्षेत्रं वित्तीय समावेशः अन्ताराष्ट्रिय करः इति विषयेषु त्रयः सत्रेषु आयोजिता एषा सभा। सः अवदत् यत् G20 सदस्याः आर्थिक विकासः वित्तमन्त्री च सहितं एकविंशति शताब्द्याः वैश्विक नीतिषु सहमताः सन्ति। वित्तमन्त्री निर्मला सीतारमणः भारतीय रिजर्व बैंकस्य राज्यपालः शक्तिकांत दासः सह अध्यक्षतया सभाम् अकरोत्। G20 सदस्यानां त्रयोदश आमन्त्रित देशानां विभिन्नानां अन्ताराष्ट्रिय क्षेत्रीय संस्थानानां च प्रायः सार्ध त्रिशत प्रतिनिधिभिः सह अस्मिन् सत्रे भागं गृहीतः। वैश्विक अर्थव्यवस्थायाः अन्ताराष्ट्रिय वित्तीय व्यवस्थायाः च विषये एकस्मिन् सत्रे सदस्याः वैश्विक आर्थिक परिदृश्यस्य मुख्य चुनौत्यस्य विषये चर्चां कृतवन्तः, यत्र युक्रेन युद्धं खाद्य ऊर्जा
असुरक्षा जलवायु परिवर्तनम् वित्तीय स्थिरताया वर्तमान जोखिमा च सन्ति। जलवायु वित्त विषये वार्ता समीचीन दिशि प्रगच्छति इति सभायाम् उल्लेखितम्। सदस्या सहमता यत् G20 वैश्विक आर्थिक पुनरुत्थानाय अनुकूल शासनस्य प्रवर्धनार्थं योगदानं दातुं शक्नोति। अद्य देशस्य विभिन्नेषु भागेषु वैशाली, विशु, रोंगाली बिहु, नवावर्ष, वैशाखादि, मेषादि, पुठड्डु, पिरच्चु च उत्सव आचर्यन्ते। राष्ट्रपति द्रौपदी मुर्मू अवदत् यत् अस्माकं देशस्य विभिन्नेषु भागेषु आचरिता एते कृषक पर्वणि भारतस्य समृद्ध सांस्कृतिक विरासतां विविधतां च प्रदर्शयन्ति। उत्सव सन्देशेषु सम्मिलित उपराष्ट्रपति जगदीप धनखड अवदत् यत् एते उत्सव भारतस्य विविध संस्कृते परम्पराया च अभिन्न भाग सन्ति ये एकताया सौहार्दस्य भ्रातृत्वस्य च भावनाया प्रतीका सन्ति। प्रधानमन्त्री नरेन्द्रमोदी वैसाखी, बोहाग बिहु, महाबिशुबा च पन संक्रांति, ओडिया नववर्ष, पुथांड् च शुभ अवसरे जनान् अभिवादनं कृतवान्। ट्वीट मालायां मोदी महोदय आशां कृतवान् यत् एष अवसर समाजे एकत्रताया बन्धनं गभीरं करिष्यति इति। सः सर्वेषां कृते अग्रे स्वस्थं सुखदं च वर्षं भवतु इति कामनाम् अकरोत्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जाल पटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशेऽपि उपलब्धो भविष्यति। विदेश मन्त्रिणा डॉ एस जयशंकरेण ह्यः मोजाम्बिकस्य मापुहो नगरे तत्रत्य संसदः एस पेरांक बियास इत्यस्य अध्यक्षेण साकं सम्मेलनं विधाय स्वीय कार्यक्रमाः शुभारम्भिताः। तत्र देशयोर्मध्ये ऐतिहासिक सहयोग विषयेऽपि चर्चा संजातास्ति। मोजाम्बिकस्य सतत विकासाय भारतदेशेन समर्थनं पुनः व्याहृतम्। संवादे आतंकवादं सम्मुखीकरणं आपदानाम् अपाकर्तुं हरित विकासे केन्द्रीभूतं वर्तते। डॉ एस जयशंकरेण बूजी सेतोः दृश्य श्रव्य माध्यमेन समुद्घाटितः। सेतोः अयं शतोत्तर द्वित्रिंशत् किलोमीटर दीर्घः बूजी नोवा सोफाला मार्गीय परियोजनायाः अंशो वर्तते। सेतोः अयं भारत मोजाम्बिक एकतायाः मैत्र्याः दृष्टान्तो वर्तते। मोजाम्बिक देशे भारतीय उच्चायोगेन एकस्मिन् ट्वीट सन्देशं भणितं यत् सेतोः कारणात् बहूनां जनानां जीवने परिवर्तनं भविष्यति। विदेशमन्त्रिणा तत्रत्य परिवहन संचार मन्त्रिणा रेल प्राधिकरणस्य अध्यक्षेण माउटुस मागाला वर्येण साकं वार्तालापमपि विहितम्। रेल इंडिया टेक्निकल एंड इकोनॉमिक्स सर्विस राइट्स इत्यस्य अध्यक्षेण राहुल मित्तल वर्येण सममपि यात्रया सहभागं कृतम्। जितेन्द्र सिंहः अमेरिकी प्रतिनिधिमण्डलम् अमेरिकी सिनेटर टॉड यंग इत्यस्य नेतृत्वे उच्चस्तरीयस्य अमेरिकी प्रतिनिधिमण्डलस्य अद्य नवदिल्ली नगरे विज्ञान प्रौद्योगिकी मन्त्री डॉ जितेन्द्र सिंह महोदयेन साकं सम्पर्क विहित। समागमे टॉड यंग कृत्रिम बुद्धि, साइबर सुरक्षा, अर्धचालक, स्वच्छ ऊर्जा, जैव प्रौद्योगिकी, रक्षा इत्यादिषु क्षेत्रेषु भारतेन सह गहनतर द्विपक्षीय सहकार्यं याचितवान्। अस्मिन् अवसरे डॉ जितेन्द्र सिंह अवदत् यत् विगत नव वर्षेष् सर्वकारेण सामान्य जनस्य कृते जीवनस्य सहजताम् आनेतुं विज्ञान आधारित समाधान द्वारा सामाजिक क्षेत्रस्य योजना कार्यान्वितुं प्रयत्न कृत। सः अवदत् यत् तस्य मन्त्रालय बायोटेक समर्थनम् अपि करिष्यति। इति वार्ताः।